जटाजूट समायुक्तं अर्धेन्दुकृतशेखरं लोचनत्रय संयुक्त्यां पूर्णेन्दुसदृशाननम् अतशी पुष्पवर्णाभं सुप्रतिष्ठं सुलोचनं नवयौवन सम्पन्न्यं सर्वावरणभूषितं सुचारुदशनं तद्वत् पिनोन्नोतपयोधरं त्रिभंगस्थान संस्थानं महिषासुरमर्दिनिं मृणालायत संस्पर्श दशबाहुसमन्वितं त्रिशूलं दक्षिणे पानौ खर्गं चक्रं क्रमाददः तीक्ष्णबाणं तथा शक्ति दक्षिणेशो विचिन्तयेत् खेटकं पूर्णचापं च पाशमङ्कुशमेव च घण्टाम्बपरशुं वापि वामता सन्निवेशयेत् अधस्थान्महिषं तद्वद् विशिरस्कं प्रदर्शयेत् शिरश्चेदद्भवं तद्दानवं खरगं पाणिनं रीदिशूलेन निर्वेण्यं निर्यदन्त्रविभूषितं रक्तारक्तिकृतङ्गंश्च रक्तविस्फुरितक्षणं वेष्टितं नागपाशेन भ्रुकुटीविशनाननम् शपाशवामहस्तेन धृतकेशं च दुर्गया वमद्रूधीरवृत्यं च दिव्यासिंहं प्रदर्शयेत् दिव्यास्तु दक्षिणपादं समं सिंहोपरिस्थितं किञ्चिदुद्ध्यं तथा वामङ्गुष्ठं महिषोपरि शत्रुक्षयकरिं देवीं दैत्यदानपदर्पहम् प्रसन्न्यवदनं देवीं सर्वकामफलप्रदां स्तुवमानं च तद्रूपममरै सन्निवेशयेत् उग्रचण्डा प्रचण्डा च चण्डग्रा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपातिचण्डिका शक्तिभिरष्टाभिः सततं परिवेष्टयेत् चिन्तयेज्जगत्यां धात्रीं धर्मकामार्थमोक्षदाम्।